नमस्काराः बन्धवः सिद्धान्तकौमुद्याः भ्वादिप्रकरणपाठे अद्य एकाधिकद्विशततमे भवतां सर्वेषां स्वागतम् अस्ति। विगते पाठे गुपादीनां चतुर्णां धातूनां सन्नन्तानां रूपाणि निगदितानि। गुपधातोः निन्दायाम् अर्थे सन् भवति नित्यमेव। पिजधातोः क्षमायाम् अर्थे सन् भवति। मानधातोर्जिज्ञासायाम् अर्थे सन् भवति। बधधातोश्च चित्तविकारे अर्थे सन् प्रत्ययो भवति। अतः निन्दायाम् अर्थे जुगुप्सधातोः प्रयोगो भवति। क्षमायाम् अर्थे तितिक्षधातोः प्रयोगो भवति। जिज्ञासायाम् अर्थे मीमांसधातोः प्रयोगो भवति। चित्तविकारे अर्थे च बीभत्सधातोः प्रयोगो भवति। बीभत्सः एकः रसः वर्तते। काव्यशास्त्रे प्रोक्तेषु नवसु रसेषु बीभत्सनामकः अपि रसो भवति। चित्तविकारात्मा। जुगुप्सा शब्दस्तु प्रसिद्ध एव। जुगुप्सकार्थकानां धातूनां योगे अपादान संज्ञा भवति। जुगुप्सा विराम प्रमादार्थानाम् इति वाच्यं वार्तिकेन। पापाज्जुगुप्सते उदाहरणं वर्तते। तितिक्षा शब्दस्तु सुतरां प्रसिद्ध एव। का भवति तितिक्षा? शीतोष्णादि सुख दुःखादि द्वंद्व सहिष्णुता भवति तितिक्षा। मीमांसा शब्दस्तु शास्त्रद्वय रूपेण प्रसिद्धः। पूर्व मीमांसा उत्तर मीमांसा च। पूर्व मीमांसा यद्दर्शनं तत् मीमांसा शब्देन प्रसिद्धम्। उत्तर मीमांसा यद्दर्शनं तद् वेदांत शास्त्र रूपेण प्रसिद्धम्। एवं च चतुर्णामपि सन्नन्तानां धातूनां प्रयोगाः उक्ताः। ततः अग्रे रभराभस्ये इति धातुम् आरभ्य केषाञ्चित् धातूनां रूपाणि उच्यन्ते। रभ धातुः वर्तते राभस्ये अर्थात शीघ्री भावे अर्थे। शीघ्रता संपादने अर्थे कस्याञ्चिदपि क्रियायां शीघ्रतया यत् क्रिया संपादनं निष्पादनं तस्मिन् अर्थे अयं धातुः वर्तते। किन्तु आङ् पूर्वकः प्र आङ् इत्युपसर्गद्वयपूर्वकश्चायं धातुः क्रियायाः प्रारम्भे अर्थे कस्यचिदपि कार्यस्य प्रारम्भे अर्थे प्रयुज्यते। नीतिशतकस्य सुप्रसिद्धं पद्यं वर्तते स्मर्यतां। तत्र अस्य प्र आङ् पूर्वकस्य धातोः प्रयोगोऽस्ति। प्रारभ्यते न खलु विघ्न भयेन नीचैः। प्रारभ्य विघ्न विहता विरमन्ति मध्याः। विघ्नैः पुनः पुनरपि प्रतिहन्यमानाः प्रारब्धमुत्तमजना न परित्यजन्ति। अत्र पद्ये प्रपूर्वकस्य आङ् पूर्वकस्य च रभधातोः वारत्रयं प्रयोगो वर्तते।
प्रथमे चरणे प्रारभ्यते प्रथमः एव शब्दः तत्र कस्मिन् अर्थे प्रत्ययो वर्तते कर्मणि अर्थे किमपि कार्यं प्रारभ्यते एव न कस्मात् कारणात् विघ्न भयात् कदाचित् विघ्नाः आगच्छेयुः अतः कार्यम् एव न आरभन्ते केचन जनाः ते जनाः के भवन्ति नीचाः प्रारभ्यते न खलु विघ्न भयेन नीचैः ये मध्यमाः भवन्ति ते प्रारभन्ते किन्तु विघ्नेषु उपस्थितेषु मध्ये एव तस्मात् कर्मणः विरमन्ति परन्तु ये उत्तम प्रकृतिकाः जनाः भवन्ति ते पुनः पुनः विघ्नेषु आगच्छत्स्वपि प्रारब्धं यत् कार्यं तत् कार्यं पूरयित्वैव सम्पाद्यैव विरमन्ति न तु मध्ये विरमन्ति। तो वारत्रयं प्रयोगः अस्ति प्रारभ्यते तिङन्त पदप्रयोगः प्रारभ्य इति अव्ययं ल्यबन्तम् अक्त्वा तो सुनकसुनः अक्त्वा प्रत्ययान्तस्य अव्ययसंज्ञा भवति अक्त्वा प्रत्ययस्य स्थाने समासे नै पूर्वेक्त्व ल्यप इत्यनेन ल्यबादेशो भवति ल्यबन्तं पदं वर्तते प्रारभ्य इति अव्ययम् प्रारब्धम् इति अक्तान्त प्रकृतिकं सुबन्तं प्रायः लोके अस्माभिः प्रपूर्वकस्य आङ्पूर्वकस्य प्रयोगः क्रियते प्रारम्भे अर्थे अस्य धातोः रूपाणि वक्तव्यानि अत्र ग्रन्थकारेण आङ्पूर्वकस्य रभधातोः रूपम् उक्तम् अस्ति आरभते इति तर्हि अस्माभिरपि आङ्पूर्वकस्यैव रूपाणि वक्तव्यानि आरभते आरभेते आरभन्ते आरभसे आरभेथे आरभध्वे आरभे आरभावहे आरभामहे लिटि रभधातोः लिटि आत्मनेपदे प्रथम पुरुषैकवचने तादेशे तस्य एषादेशे धातोर्द्वित्वे अभ्यास कार्ये रभ ए इत्यत्र किं भवति अतः एक हल मध्ये नादेशादेर लिटि इत्यनेन कित्सु प्रत्ययेषु भवति एत्वाभ्यास लोप विधिः अभ्यासस्य लोपो जायते उत्तरखंडे अवर्णस्य स्थाने अकारस्य स्थाने एत्वं जायते तेन रभ इत्यस्य स्थाने रेभ इति रूपं भवति तत्र प्रत्यययोगे रूपाणि भवन्ति रेभे रेभाते रेभिरे रेभिषे रेभाथे रेभिध्वे रेभे रेभिवहे रेभिमहे आङ्पूर्वक प्रयोगे आरेभे इति रूपं लिखितम् अस्ति अयं धातुः रभ धातुः अनिट् वर्तते अनिट् कारिकासु अस्य पाठो वर्तते यभ रभ लभ गम नम यमो रमिः भान्तेषु त्रयः धातवः अनिट्काः सन्ति यभ धातुः रभ धातुः लभ धातुश्च लिटि लकारे तो क्रादिनियमेन इडागमो जातः था सह यः से आदेशः तस्य ध्वमः वहेश्च महेश्च किन्तु अन्येषु लकारेषु लुडादिषु इडागमस्य निषेधो भविष्यति एका च उपदेशेनुदात्तात् इत्यनेन तेन लुटि रभ ता अत्र भकारः वर्तते झष् तस्मात् परः यः
तकारः तस्य धकारादेशो भवति। झषस्तथोर्धोधः इति सूत्रेण तकारस्य धकारे रभ धा, भकारस्य जस्त्वे बकारे रूपाणि भवन्ति। रब्धा रब्धारौ रब्धारः, रब्धा से रब्धा साथे रब्धाध्वे, रब्धाहे रब्धास्महे रब्धास्महे। आंग इत्युपसर्ग योगे आरब्धा इत्यादीनि रूपाणि। लृटि लकारे स्यौ प्रत्ययस्य प्राप्तस्य इडागमस्य निषेधो भविष्यति। एकाच उपदेशेनुदात्तात् इति तेन रभ स्य ते। अत्र भकारस्य सकारे परे चर्त्वं भविष्यति। भकारस्य पकारः चर्त्वे कृते रूपं भवति रप्स्यते। आंग इत्युपसर्ग योगे आरप्स्यते। आरप्स्यते आरप्स्येते आरप्स्यन्ते आरप्स्यसे आरप्स्येथे आरप्स्यध्वे आरप्स्ये आरप्स्यावहे आरप्स्यामहे। लोटि यथा लटि तद्वत् आरभताम आरभेताम आरभन्ताम आरभस्व आरभेथाम आरभध्वम आरभै आरभावहै आरभामहै। लङि आंग इत्युपसर्ग योगम विना अरभत। आंग इत्युपसर्ग योगे आरभत। अस्माभिः स्पष्टार्थं पूर्वं आंग इत्युपसर्ग योगम विनैव रूपाणि वक्तव्यानि। अरभत अरभेताम अरभन्त अरभथाः अरभेथाम अरभध्वम अरभे अरभावहि अरभामहि। यदि आंग इति उपसर्गः योज्यते तर्हि रूपाणि भवन्ति आरभत आरभेताम आरभन्त आरभथाः आरभेथाम आरभध्वम आरभे आरभावहि आरभामहि। विधिलिंगी रभेत रभेयाताम रभेरन रभेथाः रभेयाथाम रभेध्वम रभेय रभेवहि रभेमहि। आशीर्लिंगी स्युडागम विशिष्टस्य प्रत्ययस्य प्राप्तस्य इडागमस्य निषेधो भवति। भकारस्य चर्त्वेन पकारादेशो भवति। तेन रूपाणि भवन्ति रप्सिष्ट रप्सियास्तां रप्सिरन् रप्सिष्ठाः रप्सियास्थां रप्सिध्वं रप्सिय रप्सिवहि रप्सिमहि। लुङि प्रथम पुरुषैक वचने त प्रत्यये परे, मध्यम पुरुषैक वचने थास प्रत्यये परे, मध्यम पुरुष बहुवचने ध्वमि च परतः सकारस्य लोपो भवति। झलो झलि ध्वमि तु धी च। सकार लोपे कृते अरभ त तकारस्य झषस्तथोर्धोधः इति धकारादेशः। अरभ ध भकारस्य जस्त्वं बकारः अरब्ध इति रूपम् एकवचने। द्विवचने बहुवचने च सिचः सकारस्य लोपो न भवति। एकवचने तु झल परः अस्ति अतः लोपो भवति। द्विवचने आकारः परः वर्तते, बहुवचने अकारः परो वर्तते अतः तत्र लोपो न भवति। सम्मेलने रूपाणि भवन्ति अरब्ध अरप्साताम् अरप्सतः अरब्धाः अरप्साथाम् अरब्ध्वम् अरप्सि अरप्स्वहि अरप्स्महि। प्रथम पुरुषैक वचने यथा तकारस्य धत्वं भवति तथा मध्यम पुरुषैक वचने थासः थकारस्य स्थाने अपि धकारादेशो भवति। झषस्तथोर्धोधः इति सूत्रेण सकारस्य झलो झलि इति लोपो भवति। अतः
रूपम भवति अरब्धाः। लृङि लकारे अरप्स्यत अरप्स्येताम अरप्स्यन्त अरप्स्यथाः अरप्स्येथाम अरप्स्यध्वम अरप्स्ये अरप्स्यावहि अरप्स्यामहि। आंग इत्युपसर्ग योगे तु आरप्स्यत आरप्स्येताम आरप्स्यन्त आरप्स्यथाः आरप्स्येताम आरप्स्यध्वम आरप्स्ये आरप्स्यावहि आरप्स्यामहि। प्रारम्भः इति यद् उच्यते तत्रापि अयमेव धातुः। प्र उपसर्ग पूर्वकः आंग इत्युपसर्ग पूर्वकश्च तत्र नुमागमः अस्ति। रभ धातुः रूपाणि उक्तानि। एवमेव अग्रे लभ धातुः वर्तते, तस्यापि रूपाणि भवन्ति। धातुरस्ति डुलभश् प्राप्तौ। प्राप्तौ अर्थे लाभे अर्थे धातुरस्ति। तत्र डुः इत्संज्ञकः वर्तते आदिर्यि टुडवः, शः इत्संज्ञकः वर्तते हलन्त्यं। तयोर्लोपे धातुः अवशिष्यते लभ। लभ धातुः रूपाणि लटि लभते लभेते लभन्ते लभसे लभेथे लभध्वे लभे लभावहे लभामहे। लिटि प्रथम पुरुषैक वचने आत्मने पदे तादेशे तस्य एषादेशे धातोर्द्वित्वे अभ्यास कार्ये ल लभ ए। अतः एक हल मध्ये नादेशादेर लिटि इति एत्वाभ्यास लोपयोः जातयोः किं भवति रूपम लेभ ए सम्मेलने लेभे। लेभे लेभाते लेभिरे लेभिषे लेभाथे लेभिध्वे लेभे लेभिबहे लेभिमहे। अयमपि धातुः अनिट् वर्तते। लिटि क्रादिनियमात् इडागमो भवति से इत्यस्य ध्वे इत्यस्य वहे महे इत्यनयोश्च। लुटि यथा रब धातोः रब्धा तथैव लभ धातोः लब्धा। एकाच उपदेशेन उदात्तात् इत्यनेन तासः इडागम निषेधे लभ ता तत्र भकारात् परस्य तकारस्य झषस्तथोर्ध्वोधः इति धकारादेशः। तस्मिन् परे भकारस्य जस्त्वं बकारः। तेन रूपाणि भवन्ति लब्धा लब्धारौ लब्धारः लब्धासे लब्धासाथे लब्धाध्वे लब्धाहे लब्धास्महे लब्धास्महे। एवमेव लृटि तत्रापि स्यस्य इडागम निषेधे भकारस्य चर्त्वेन पकारो भवति। रूपाणि भवन्ति लप्स्यते लप्स्येते लप्स्यन्ते लप्स्यसे लप्स्येथे लप्स्यध्वे लप्स्ये लप्स्यावहे लप्स्यामहे। लोटि लभताम लभेताम लभन्ताम लभस्व लभेथाम लभध्वम लभै लभावहै लभामहै। लङि अलभत अलभेताम अलभन्त अलभथाः अलभेथाम अलभध्वम अलभे अलभावहि अलभामहि। विधिलिङि लभेत लभेयाताम लभेरन् लभेथाः लभेयाथाम लभेध्वम लभेय लभेवहि लभेमहि। आशीर्लिङि स्युडागम विशिष्टस्य प्रत्ययस्य यः इडागमः प्राप्तः तस्य एकाच उपदेशेन उदात्तात् इति निषेधे भकारस्य चर्त्वे पकारे रूपाणि सन्ति लप्सिष्ट लप्सियास्तां लप्सिरन् लप्सिष्ठाः लप्सियास्थां लप्सिध्वं लप्सिय लप्सिवहि लप्सिमहि। लुङि यथा रव धातोः तथैव लभ धातोः त प्रत्यये परे थासि प्रत्यये परे ध्वमि च परे सकार लोपो भवति। अन्यत्र सकारः श्रूयते। अलब्ध अलप्साताम अलप्सत अलब्धाः अलप्साथाम अलब्ध्वम
अलप्सि अलप्स्वहि अलप्स्महि लृङि अलप्स्यत अलप्स्येताम् अलप्स्यन्त अलप्स्यथाः अलप्स्येथाम् अलप्स्यध्वम् अलप्स्ये अलप्स्यावहि अलप्स्यामहि। एवं च अद्य द्वयोः धातोः रूपाणि उक्तानि। अत्रैव पाठः विरमतु। ओम शांति शांति शांति।